अथ 33 सर्गः। तस्य तद्वचनम् श्रुत्वा कुशनाभस्य धीमतः शिरोभिश्चरणौ स्पृष्ट्वा कन्याशतमभाषत। वायुः सर्वात्मको राजन् प्रदर्शयितुमिच्छति, अशुभम् मार्गमास्थाय न धर्मम् प्रत्यवेक्षते। पितृमत्यस्म भद्रम् ते स्वच्छन्देन वयम् स्थिताः, पितरम् नो वृणीष्वत्वम् यदि नो दास्यते तव। तेन पापानुबन्धेन वचनम् न प्रतीच्छता, एवम् ब्रुवन्त्यः सर्वा स्म वायुनाभिहता भृशम्। तासाम् तु वचनम् श्रुत्वा राजा परमधार्मिकः, प्रत्युवाच महातेजाः कन्याशतमनुत्तमम्। क्षान्तम् क्षमावताम् पुत्र्यः कर्तव्यम् सुमहत्कृतम्, ऐकमत्यमुपागम्य कुलम् चावेक्षितम् मम। अलङ्कारो हि नारीणाम् क्षमा तु पुरुषस्य वा, दुष्करम् तच्च वैक्षान्तम् त्रिदशेषु विशेषतः। यादृशी वः क्षमा पुत्र्यः सर्वासामविशेषतः, क्षमादानम् क्षमा सत्यम् क्षमा यज्ञाश्च पुत्रिकाः, क्षमा यशः क्षमा धर्मः क्षमायाम् विष्ठितम् जगत्। विसृज्य कन्याः काकुत्स्थराजा त्रिदश विक्रमः, मन्त्रज्ञो मन्त्रयामास प्रदानम् सह मन्त्रिभिः। देशे काले च कर्तव्यम् सदृशे प्रतिपादनम्, एतस्मिन्नेव काले तु चूली नाम महाद्युतिः। ऊर्ध्वरेताः शुभाचारो ब्राह्मम् तप उपागमत्, तपस्यन्तमृषिम् तत्र गन्धर्वी पर्युपासते। सोमदा नाम भद्रम् ते ऊर्मिलातनया तदा, सा च तम् प्रणता भूत्वा शुश्रूषणपरायणा। उवासकाले धर्मिष्ठा तस्यास्तुष्टो भवद्गुरुः, स च ताम् कालयोगेन प्रोवाच रघुनन्दन। परितुष्टोऽस्मि भद्रम् ते किम् करोमि तव प्रियम्। परितुष्टम् मुनिम् ज्ञात्वा गन्धर्वी मधुरस्वरम्, उवाच परमप्रीता वाक्यज्ञा वाक्यकोविदम्। लक्ष्म्या समुदितो ब्राह्म्या ब्रह्मभूतो महातपाः, ब्राह्मेण तपसा युक्तम् पुत्रमिच्छामि धार्मिकम्। अपतिश्चास्मि भद्रम् ते भार्या चास्मि न कस्यचित्, ब्राह्मेणोपगतायाश्च दातुमर्हसि मे सुतम्। तस्याः प्रसन्नो ब्रह्मर्षिर्ददौ ब्राह्ममनुत्तमम्, ब्रह्मदत्त इति ख्यातम् मानसम् चूलिनः सुतम्। स राजा ब्रह्मदत्तस्तु पुरीमध्यवसत्तदा, काम्पिल्याम् परया लक्ष्म्या देवराजो यथा दिवम्। स बुद्धिम् कृतवान् राजा कुशनाभः सुधार्मिकः, ब्रह्मदत्ताय काकुत्स्थदातुम् कन्याशतम् तदा। तमाहूय महातेजा ब्रह्मदत्तम् महीपतिः, ददौ कन्याशतम् राजा सुप्रीतेनान्तरात्मना। यथाक्रमम् तदा पाणिम् जग्राह रघुनन्दन, ब्रह्मदत्तो महीपालस्तासाम् देवपतिर्यथा। पृष्टमात्रे तदा पाणौ विकुब्जा विगतज्वराः, युक्तम् परमया लक्ष्म्या बभौ कन्याशतम् तदा। स दृष्ट्वा वायुना मुक्ताः कुशनाभो महीपतिः, बभूव परमप्रीतो हर्षम् लेभे पुनः पुनः। कृतोद्वाहम् तु राजानम् ब्रह्मदत्तम् महीपतिम्, सदारम् प्रेषयामास सोपाध्यायगणम् तदा। सोमदापि सुतम् दृष्ट्वा पुत्रस्य सदृशीम् क्रियाम्, यथा न्यायम् च गन्धर्वी स्नुषास्ताः प्रत्यनन्दत। स्पृष्ट्वा च ताः कन्याः कुशनाभम् प्रशस्य च। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 33 सर्गः।